षोडशाधिकशततमः सर्गः। खरविप्रकरणकथनं। प्रतिप्रयाते भरते वसन् रामस्तपोवने लक्षयामास सोद्वेगमाथौत्सुख्यं तपस्विनां ये तत्र चित्रकूटस्य पुरस्तात्तपसाश्रमे राममाश्रित्य निरस्तानलक्ष्यदुत्सुकान् नयनैर्भ्रुकुटिभिश्च रामं निर्दिश्य शङ्किताः अन्योन्यमुपजल्पन्तः शनैश्च कुर्मिथः कथाः तेषामौत्सुक्यमालक्ष्य रामस्त्वात्मनि शङ्कितः कृताञ्जलिरुवाचेदं ऋषिं कुलपतिं ततः न कच्चिद्भगवान् किञ्चित् पूर्ववृत्तमिदं त्वयि दृश्यत् विकृतं येन विक्रियान्ते तपस्विनः प्रमादाच्चरितं कच्चित् कच्चिन्नावरजस्य मे लक्ष्मणस्य ऋषिभिर्दृष्टं नानुरूपमिवात्मनः कच्चिच् शुश्रूषमाणावः शुश्रूषणपरा मयि प्रमदाभ्युचितां मृत्युं सीतायुक्तान्न वर्तते अथर्षिर्जरया वृद्धस्तपसा च जराङ्गतः वेपमान इवोवाच रामं भूतदया परं कुतः कल्याणसत्त्वायाः कल्याणाभिरतेस्तथा चलनन्तात वैदेह्यस्तपस्विषु विशेषतः त्वन्निमित्तमिदं तावत् तपसान् प्रतिवर्तते रक्षेभ्यस्तेन संविज्ञाः कथयन्ति मिथः कथाः रावणावरजः कश्चित् खरो नामेह राक्षसः उत्पाट्यतापसान् सर्वान् जनस्थाननिकेतनान् दृष्टश्चाचितकाशी च नृशंसः पुरुषादकः अवलिप्तश्च पापश्च त्वाञ्च तात न मृष्यते त्वं यदा प्रभृति यस्मिन् आश्रमे तात वर्तसे तदा प्रभृति रक्षांसि विप्रकुर्वन्ति तापसान् दर्शयन्ति हि भीभत्सैः क्रूरैर्भीषणकैरपि नानारूपैर्विरूपैश्च रूपैर्विकृतदर्शनैः अप्रशस्तैरशुचिभिः सम्प्रयोज्य च तापसान् प्रतिघ्नन्त्यपरान् क्षिप्रं मायया पुरतस्थितान् तेषु तेष्वाश्रमस्थानेष्वबुद्धमवलीय च रमन्ते तापसांस्तत्र नाशयन्तोऽल्पचेतसः अपक्षिपन्ति सृग्भाण्डानग्नीन् सिञ्चन्ति वारिणा कलशांश्च प्रमद्नन्ति हवने समुपस्थिते तैर्दुरात्मभिरामृष्टानाश्रमान् प्रजिहासवः गमनायान्यदेशश्च चोदन्यान्त्रशयोद्यमां तत्पुरा राम शारीरामुपहिंसां तपस्विशो दर्शयन्ति हि दुष्टास्ते त्यक्ष्याम इममाश्रमं बहुमूलफलं चित्रमविदूरादितो वनम् अश्वस्याश्रममेवाहं श्रयिष्ये सगणः पुनः खरस्त्वय्यपि चाद्युक्तं पुरा तात प्रवर्तते सहस्माभिरितो गच्छ यदि बुद्धिः प्रवर्तते सकलत्रस्य सन्देहो नित्यं यत्तस्य राघव समर्थस्यापि हि सतो वासो दुःखमिहाद्यते इत्युक्तवन्तं रामस्तं राजपुत्रस्तपस्विनं न शशाकोत्तरैर्वाक्यैरवोढुं समुत्सुकम् अभिनन्द्य समापृच्छ समाधाय च राघवं स जगामाश्रमं त्यक्त्वा कुलैः कुलपतिः सह रामः संसाध्य त्वर्षि गणमनुगमनाद्देशात्तस्मात् कुलपतिमभिवाद्य ऋषिं सम्यक् प्रीतैस्तैरनुमत उपदिष्टार्थः पुण्यं वासाय स्वनिलयमभिसम्पेदे आश्रमाद्यशिविरहितं प्रभुः क्षणमपि न विजहौ स राघवः राघवं हि सततमनुगतास्तापसाश्चार्षचरितधृतगुणाः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् अयोध्याकाण्डे खरविप्रकरणकथनं नाम षोडशाधिकशततमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।